अङ्गं हरेः पुलकभूषणमाश्रयन्ति। भृङ्गाङ्गनेव मकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला। माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः। प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया। తాకట్టులో ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम्। आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशन्निषीदतु मयि क्षणमीक्षणार्थम्। इन्दीवरा सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनपपक्षनेत्रम्। भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः। धाराधरे स्फुरति या तटिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्ति। भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया। हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला। कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात्। माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मायापतेत्तदिह मन्दरमीक्षणार्थम्। मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम्। अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरम्। नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा। दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टाम्। पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति। शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थिताय। तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभासनायै। नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै। नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदेवपरायै। नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै। नमोऽस्तु विष्णोरुरसि स्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै। नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै। नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिः अर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाणि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकादिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमद्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टा अष्टापदैम्बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं। कमलासनपाणिना ललाटे लिखितामक्षरं पङ्क्तिमस्य जन्तोः परिमार्जय मातरं घ्रीणते धनिकद्वारनिवासदुःखदोग्धीम्। अम्बोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरा सहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनपपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मायापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभासनायै। नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै। नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदेवपरायै। नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै। नमोऽस्तु विष्णोरुरसि स्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै। नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै। नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिः अर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाणि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः वाह सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमद्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टा अष्टापदैम्बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं। कमलासनपाणिना ललाटे लिखितामक्षरं पङ्क्तिमस्य जन्तोः परिमार्जय मातरं घ्रीणते धनिकद्वारनिवासदुःखदोग्धीम्। अम्बोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः। कारुण्यतः कल्पय पद्मवासे। लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम्। इन्दीवरा सहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्दम्। आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति। भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मायापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभासनायै। नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै। नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदेवपरायै। नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै। नमोऽस्तु विष्णोरुरसि स्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै। नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै। नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिः अर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाणि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमद्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टा अष्टापदैम्बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं। कमलासनपाणिना ललाटे लिखितामक्षरं पङ्क्तिमस्य जन्तोः परिमार्जय मातरं घ्रीणते धनिकद्वारनिवासदुःखदोग्धीम्। अम्भोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे। लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम्। इन्दीवरा सहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति। भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मायापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभासनायै। नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै। नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदेवपरायै। नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै। नमोऽस्तु विष्णोरुरसि स्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै। नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै। नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिः अर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि। साम्राज्यदाननिरतानि सरोरुहाणि। त्वद्वन्दनानि दुरिताहरणोद्यतानि। मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः सेवकस्य सकलार्थसम्पदाः। सन्तनोति वचनाङ्गमानसैः। त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते। धवलतरां शुकगन्धमाल्यशोभे। भगवति हरिवल्लभे मनोज्ञे। त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा। स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी। प्रातर्नमामि जगतां जननीमशेषा। लोकाधिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं। करुणापुरतरङ्गितैः अपाङ्गैः। अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं। करुणापुरतरङ्गितैः अपाङ्गैः। अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः। स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम्। त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरुतरभाग्यभागिनो। भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमद्यलसत्सरोजे। सहस्रपत्रे सुखसन्निविष्टा। अष्टापदैम्बरुहपाणिपद्मां। सुवर्णवर्णां प्रणमामि लक्ष्मीं। कमलासनपाणिना ललाटे। लिखितामक्षरं पङ्क्तिमस्य जन्तोः। परिमार्जय मातरं घ्रीणते। धनिकद्वारनिवासदुःखदोग्धीम् अम्भोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः। कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मकुलाभरणं तमालम्। अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम्। इन्दीवरसहोदरमिन्दिरायः आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनीनपक्षनेत्रं भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति। भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन। मायापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते। दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै। रत्यै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै। पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नाळीकनिभासनायै। नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। नमोऽस्तु हेमाम्बुजपीठिकायै। नमोऽस्तु भूमण्डलनायकायै। नमोऽस्तु देवादिदेवपरायै। नमोऽस्तु शार्ङ्गायुधवल्लभायै। नमोऽस्तु देव्यै भृगुनन्दनायै। नमोऽस्तु विष्णोरुरसि स्थितायै। नमोऽस्तु लक्ष्म्यै कमलालयायै। नमोऽस्तु दामोदरवल्लभायै। नमोऽस्तु कान्त्यै कमलेक्षणायै। नमोऽस्तु भूत्यै भुवनप्रसूत्यै। नमोऽस्तु देवादिभिः अर्चितायै। नमोऽस्तु नन्दात्मजवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाणि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः वाह सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमद्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टा अष्टापदैम्बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीम्। कमलासनपाणिना ललाटे लिखितामक्षरं पङ्क्तिमस्य जन्तोः परिमार्जय मातरं घ्रीणते धनिकद्वारनिवासदुःखदोग्धीम् अम्भोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्। अङ्गं हरेः पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मकुलाभरणं तमालम् अङ्गीकृता किल विभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायः। मुक्ता मुहुर्विदधती वदने मुरारेः प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। विश्वामरेन्द्रपदविप्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशन्निषीदतु मयि क्षणमीक्षणार्थम् इन्दीवरसहोदरमिन्दिरायः। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनपक्षनेत्रम् भूत्यै भवेन्मम भुजङ्गशयाङ्गनायः। कालाम्बुदालिललितोरसिकैटभारेः धाराधरे स्फुरति या तटिदङ्गनेव मातुः समस्तजगतां महनीयमूर्ति भद्राणि मे दिशतु भार्गवनन्दनायः। बाह्वन्तरे मुरजितः श्रितकौस्तुभेया हारावलीव हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयायः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजि मधुमाथिनि मन्मथेन मायापतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं च मकरालयकन्यकायः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्मघर्ममपनीय चिराय दूरम् नारायणप्रणयिनी नयनाम्बुवाहः। इष्टाविशिष्टमतयोऽपि यया दयार्द्रा दुष्ट्या त्रिविष्टपदं सुलभं भजन्ते दृष्टिः प्रहृष्टकमलोदरदीप्तिरिष्टां पुष्टिं कृषीष्ट मम पुष्करवीष्टरायः। गीर्देवतेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थिताय तस्मै नमस्त्रिभुवनैकगुरोस्तुरण्यैः। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नाळीकनिभासनायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायकायै नमोऽस्तु देवादिदेवपरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देव्यै भृगुनन्दनायै नमोऽस्तु विष्णोरुरसि स्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवादिभिः अर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाणि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरनिशं कलयन्तु मान्ये। यत्कटकटाक्षमुपसानविधिः सेवकस्य सकलार्थसम्पदाः सन्तनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनयने सरोजहस्ते धवलतरां शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यम्। दिग्बस्तिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलाप्लुताङ्गी प्रातर्नमामि जगतां जननीमशेषा लोकाधिनाथगृहिणीममृताब्धिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। कमले कमलाक्षवल्लभे त्वं करुणापुरतरङ्गितैः अपाङ्गैः अवलोकय माम किञ्चनानां। प्रथमं पात्रं अकृत्रिं दयायः स्तुवन्ति ये स्तुतिभिरमीभिः अन्वहम् त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः। बिल्वाटवीमध्यलसत्सरोजे सहस्रपत्रे सुखसन्निविष्टा। अष्टापदैम्बरुहपाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं। कमलासनपाणिना ललाटे लिखितामक्षरं पङ्क्तिमस्य जन्तोः। परिमार्जय मातरं घ्रीणते धनिकद्वारनिवासदुःखदोग्धीम्। अम्बोरुहं जन्मगृहं भवत्वा वक्षस्थलं भर्तृगृहं मुरारेः। कारुण्यतः कल्पय पद्मवासे लीलागृहं मे हृदयारविन्दम्। सुवर्णधारास्त्रोत्तरं यः शङ्कराचार्यनिर्मितं त्रिसन्ध्यं यः पठेन्नित्यं स कुबेरसमो भवेत्।